नमस्ते। हस्ताक्षरलेखनाभिमानः। मम हस्ताक्षरे मम लेखनाभिमानः। प्रतिमासं हस्ताक्षराभिमानाय प्रेरणा। प्रथमः मासः। विचारलहरीतः संस्कृतसाहित्ये सार्वकालिकानि मौल्यानि इत्यस्य एकं पुटम्। संस्कृतसाहित्यम् इत्ययं शब्दो व्यापकम् अर्थम् अभिधत्ते। आवेदेभ्यः आचाद्यतनात् साहित्यात् सर्वं संस्कृतभाषायाम् उपलभ्यमानं वाङ्मयं गृह्यते अर्थत्वेनास्य शब्दस्य। प्राचीने काले एव महान् आसीत् वाङ्मयप्रपञ्चः। यदाह भगवान् पतञ्जलिः पस्पशाह्निके महान् शब्दस्य प्रयोगविषयः। चत्वारो वेदाः साङ्गाः सरहस्याः पुराणम् इतिहासो वाको वाक्यम् इति। तदुत्तरकालिकं संस्कृतवाङ्मयं विशालतरम्। काव्यानि, नाटकानि, चम्पूः, सूत्राणि, शास्त्राणि, व्याख्यानानि, खण्डनानि, मण्डनानि इति अनन्तः शब्दव्यापारविषयः। इत्थम् अतिविशाले साहित्ये शेमुषीणाम् आनन्त्यात् बहवो विचाराः प्रस्तुताः भवन्ति इत्येतत् न आश्चर्यकरम्। नानामनीषिणो बहुधा चिन्तयन्ति विचित्राः बुद्धिव्यापाराः। तत्र केषाञ्चित् विचाराः इतरेषां विरुद्धाः अपि भवेयुः। एवं स्थिते समग्रं संस्कृतसाहित्यं किं मौल्यं प्रतिपादयति प्रतिबिम्बयति वेति वक्तुं न सुकरम्। अपि च मौल्यशब्दः कस्मिन् अर्थे ग्राह्यः इति प्रश्नोऽपि दुरुत्तरः। नेदं पदं प्राचीनेषु रामायणमहाभारतप्रभृतिषु ग्रन्थेषु उपलभ्यते। मूल्यशब्दस्तु सुप्रसिद्धः यस्य कस्यापि वस्तुनः अर्घो मूल्यशब्देन कथ्यते। यावता धनेन वस्तु क्रेतुं शक्यते तावत् धनं तस्य मूल्यम् इति व्यवहरन्ति जनाः। मूल्यम् एव मौल्यम् इति स्वार्थिकम् अणं कृत्वा मौल्यशब्दं निष्पाद्य आङ्ग्लभाषायाः वैल्यू इति शब्दस्यार्थे प्रयुञ्जते अद्यतनाः। वैल्यूस् इति बहुवचने यदा शब्दः प्रयुज्यते आङ्ग्लभाषायां तदा तस्य मोरल् और प्रोफेशनल् स्टैण्डर्ड्स् ऑफ बिहेवियर प्रिन्सिपल्स् इत्यर्थो भवति। एवं च यानि तत्त्वानि समाजः व्यक्तिर्वा मुख्यतया अनुल्लङ्घनीयतया परिगणयति तानि मौल्यपदेन कथ्यन्ते इत्यहं भावयामि। मौल्यशब्दः प्राचीनैः न प्रयुक्तः इत्येतावता तेषां मौल्यपरिकल्पना एव न आसीदिति नैव मन्तव्यम्। एकैकम् अपि अर्थं द्योतयितुं विभिन्नेषु कालेषु भिन्नाः शब्दाः प्रयुज्यन्ते। सत्यं, धर्मः, निष्कपटता, गुरुभक्तिः, दैवभक्तिः, देशभक्तिः इत्यादीनि तत्त्वानि बहुधा प्रतिपादितान्येव प्राचीनसाहित्ये। तान्येव केचन गुणाः इति अब्रुवन्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् इत्यादौ गुणशब्देन किम् अभिप्रेतम्? रूपरसगन्धस्पर्शादयः तार्किकाभिमताः गुणाः नैव तत्र अभिप्रेताः। किन्तु सत्यं, शीलं, वात्सल्यं, धैर्यं, पितृभक्तिः इति एतादृशाः एव गुणाः उद्दिष्टाः। आधुनिकाः मौल्यानि साधनीभूतानि मौल्यानि साध्यभूतानि इति द्विधा विभज्यन्ते। हस्ताक्षरलेखनाभिमानः। सर्वे भागं स्वीकुर्वन्तु। नमस्ते।